श्रीसङ्कटनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै
नता स्मो नता स्मः नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्मो नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा त्रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्मो नता स्मः नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्मो नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा त्रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्मो नता स्मः नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्मो नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा त्रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्मो नता स्मः नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्बो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्मो नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य
तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्मः नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कुर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्मः नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कुर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्मः नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कुर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नता स्म नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नता स्म सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः
पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्यदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः।
नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे कदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्ता पीतामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गेशतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कूर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे
विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्ता पितामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कुर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्ता पितामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्य कुर्मादि नानास्वरूपः सदा भक्तकार्योद्य तया त्रिहन्त्रे विधात्रादिसर्ग स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाक कत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्ता पितामृत्युदुःखा चलध्वंसदम्भो लये विष्णवे ते भुजङ्गे सतल्पे शयनाकृचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। इति श्री पद्मपुराणे पृथुनारदसंवादे सङ्कटनाशन विष्णुस्तोत्रं सम्पूर्णम्।